ఇప్పుడు నేను అమ్మవారి యొక్క దేవస్థానంలో ఉన్నాను. జిల్లెళ్ళమూడమ్మ ఆస్థానంలో. ఇక్కడ ఈ ఆస్థానంలో అమ్మవారి సేవ చేస్తున్నటువంటి పండితులు, వేదం నేర్చుకున్నటువంటి వారు, వారిని ప్రార్థించాను. అయ్యా కొంచెం మన్నించి నేను దత్తభక్తుడిని, స్వామికి దత్తాత్రేయ స్వామి వారికి సావిత్రి పన్నం ఉంటే చాలా ఇష్టమట. శ్రీపాద శ్రీవల్లభ స్వామి వారు అదృశ్యమయ్యే సమయంలో సావిత్రి పన్నాన్ని చదువుతుండగా వారు అదృశ్యం అవ్వడం జరిగింది. సో ఆ విషయాన్ని చెప్పడానికి ప్రార్థిస్తే వారు సంతోషించి చదవడానికి సిద్ధపడ్డారు. దురదృష్టవశాత్తు మొదటిసారి చేసిన రికార్డింగ్ అవ్వలేదు. మళ్ళీ రెండోసారి ప్రార్థించాను. వారు తప్పకుండా చేస్తాను మనిషి వరి అవ్వకుండా అన్నారు. అమ్మవారికి పూజ కంప్లీట్ చేసి వచ్చేటప్పుడు చూస్తున్నారు. ఇది వీరి పేరు దత్తసాయి గారు వారి పేరు. అమ్మవారి సేవకులు. మరి ఇప్పుడు వారు ఈ సావిత్రి పన్నము అనేటటువంటి ఈ పన్నాన్ని చదువుతారు. ఇది విని ఆనందించండి, సకల శుభాలను పొందండి. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనా ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణస్పత శృణ్వన్నోతిభిः సేదసాదనం. శ్రీ మహాగణాధిపతయే నమః. प्रणो देवी सरस्वती वाजभिर्वाजनीवती धीनामवित्रियवतु. श्रीमहासरस्वती नमः. श्रीगुरुभ्यो नमः. हरिः ओम्. ओम संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानतु. संकल्पमानं प्रकल्पमानमुपकल्पमानमुपकल्प्तं क्लुप्तं. श्रेयोपसीय आयत्सम्भूतं भूतं. चित्रकेतु प्रभानाभान् सम्भान्. ज्योतिष्मापुस्तेजस्वानाथपुष्पन्नभितपन्नो रोचनो रोचमानशोभनशोभमानः कल्याणः. दर्शा दृष्टा दर्शता विश्वरूपा सुदर्शना. आप्यायमानाप्याय संहृतेराः आपूर्यमाना पूरयन्ति पूर्णा पूर्णभासी. दाता प्रदाता नन्दो मोदः प्रमोदः. आवेशयन् निवेशयन् संवेशनः सकोशान्तः शान्तः. आभवन् प्रभवन् सम्भवन् सम्भूतो भूतः. प्रस्तुतं विष्णुतगुं सद्गुस्तुतं कल्याणं विश्वरूपं. शुक्रममृतं तेजस्वी तेजस्समिद्धम्. अरुणं भानुमन्मरीचिमदभितभक्तपस्वतु. सविता प्रसविता दीप्तो दीपयन् दीप्यमानः. ज्वलन् ज्वलिता तपन् वितपन् सन्तपन्नो. रोचनो रोचमानः शुम्भो शुम्भमानो भामः. सुता संवती प्रसुता सूयमानाभिषूयमाना. प्रीतिः प्रभा संवादृभ्यस्तर्पयन्ति. कान्ता काम्या कामजाता युष्मती कामदुघा. अभिशास्तानुमन्तानन्दो मोदः प्रमोदः. आसादयन् निषादयन् सगोसादनः सगोसन्नः सन्नः. आभूर्विभो प्रभो शम्भोर्भुवः. पवित्रं भवयिष्यन् भूतो मेध्यः. यशो यशस्वानायुरमृतः. जीवो जीविष्यन् स्वर्गो लोकः. सहस्वान् सहि यानोजस्वान् सहमानः. जयन्नभिजयन् क्षुद्रविनोद्रविनोदाः. आन्द्रपवित्रो हरिकेशो मोदः प्रमोदः. अरुणो रुणरजा पुण्डरीको विश्वजितभिदितो. आर्द्रः पिम्बमानोन्नमान् रसवान् निरावान्. सर्वौषधः सम्भरो महस्वान्. जत्काजो बत्काः षण्णकाश्यविष्टकाः. सरिसररास्तुषेरवः अचिरासोगविष्णवः. इदानीं तदानीमेतर्हि क्षिप्रमजिरम्. आसुर्निमेषः फणोद्रवन्नतिद्रवन्नो परङ्गुस्मरमान आसुराशीयाञ्जवः. अग्निष्टोम उक्त्योतिरात्रोद्विरात्रस्त्रिरात्रश्चतुरात्रः. अग्निर्ऋतुः सूर्य ऋतुश्चन्द्रमा ऋतुः. प्रजापतिः संवत्सरो महान्कः. भूरग्निं च पृथिवीं च मां च त्रिगुष्टलोकान् संवत्सरं च. प्रजापतिस्त्वा साधयतु तया देवतयाङ्गिरस्वध्रुवासीद. भुवो वायुं चान्तरिक्षं च मां च त्रिगुष्टलोकान् संवत्सरं च. प्रजापतिस्त्वा साधयतु तया देवतयाङ्गिरस्वध्रुवासीद. स्वरादित्यं च दिवं च मां च त्रिगुष्टलोकान् संवत्सरं च. प्रजापतिस्त्वा साधयतु तया देवतयाङ्गिरस्वध्रुवासीद. भूर्भुवस्वश्चन्द्रमसं च दिशश्च मां च त्रिगुष्टलोकान् संवत्सरं च. प्रजापतिस्त्वा साधयतु तया देवतयाञ्जरस्वध्रुवासीद. त्वमेव त्वां वेत्थयोऽसि सोऽसि. त्वमेव त्वामचैषीः. चितश्चासि सञ्चतश्चास्यज्ञे. एतावाकुश्चासि भूयाकुश्चास्यज्ञे. यत्ते अग्नेऽन्यो नय्यतु तेऽतिरिक्तम्. आदित्यास्तदङ्गिरसश्चिन्वन्तु. विश्वे ते देवाश्चितिमा पूरयन्तु. चितश्चासि सञ्चतश्चास्यज्ञे. एतावाकुश्चासि भूयाकुश्चास्यज्ञे. आते अग्ने चयेन माति चयेनायुरावृक्षि. सर्वेषां ज्योतिषा
ज्योतिर्यतदामुदेति तमसो जातमनिभृष्टमोजः तद्दे ज्योतिरिष्टके तेन मे तप तेन मे ज्वल तेन मे दीदिः यावद्देवाः यावदसाति सूर्यः यावदुदापि ब्रह्मा संवत्सरोऽसि परिवत्सरोऽसि इदावत्सरोऽसि तुवत्सरोऽसि इद्वत्सरोऽसि वत्सरोऽसि तस्य देव सन्तश्चरः ग्रीष्मो दक्षिणः पक्षः परुषः पुच्छं शरदुत्तरः पक्षः हेमन्तो मध्यं पूर्वपक्षाश्च तजः अपरपक्षाः पुरीशम् अहोरात्राणीष्टकाः अर्षभोऽसि स्वर्गो लोकः यस्यां दिशि महीयसे ततो नो मह आवः वायुर्भूत्वा सर्वादिश आवाहि सर्वादिशो न विवाहि सर्वादिशो न संवाहि चिद्याचिदिमा पृण अचिद्याचिदिमा पृण चिदसि समुद्रयोनिः इन्दुर्दक्षस्येन अर्तावाः हिरण्यपक्षशुकुनो भुरण्युः महान् सधस्थे ध्रुव आनिषत्तः नमस्ते अस्तु मामाहि पुंसीः एति प्रेतिवीति समित्युदिति दिवं मे यच्छ अन्तरिक्षं मे यच्छ पृथिवीं मे यच्छ पृथिवीं मे यच्छ अन्तरिक्षं मे यच्छ दिवं मे यच्छ अह्ना प्रसारज रात्रिजा समच रात्रिजा प्रसारज अह्ना समच कामं प्रसारज कामपुं समच भूर्भुवस्वः ओजो बलं ब्रह्मक्षत्रं यशो महतो सत्यन्तपो नाम रूपममृतं चक्षुश्रोत्रं मन आयुः विश्वं यशो महः समन्तपो हरो भाः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि शम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्ट्यं तदभ्यामरुत्स्व राज्ञी विराज्ञी सम्राज्ञी स्वराज्ञी अर्चुशोचिः तपोहरो भाः अग्निरिन्द्रो बृहस्पतिः विश्वे देवा भुवनस्य गोपाः ते मा सर्वे यशसा सगुंसृजन्तु असवे स्वाहा वसवे स्वाहा विभुवे स्वाहा विवस्वते स्वाहा अभिभुवे स्वाहा धिपतये स्वाहा दिवांपतये स्वाहा गुंहस्पत्याय स्वाहा चाक्षुष्पत्याय स्वाहा ज्योतिष्पत्याय स्वाहा राज्ञे स्वाहा विराज्ञे स्वाहा सम्राज्ञे स्वाहा स्वराज्ञे स्वाहा शोषाय स्वाहा सूर्याय स्वाहा चन्द्रमसे स्वाहा ज्योतिषे स्वाहा सर्पाय स्वाहा कल्याणाय स्वाहा अर्जुनाय स्वाहा विपश्यते पवमानाय गायत महीनधारात्यन्धो अनुषति अहिरहतीर्नामति सर्पदिग्गजम् अभ्यो न क्रीडन्न सरद्वृषा हरिः उपयामगृहीतोऽसि मृत्यवे आदिष्टं गृह्णामि ईषदेयो निर्मृत्यवे अपमृत्यमभक्षतम् अपेतस्य पथञ्जहि तथा नो अग्रहावः राजस्तोषगुं सहस्रिणम् एते सहस्रमयुतं वाजाः मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे भक्षोऽस्य मृतभक्षः तस्य ते मृत्युपीतस्यामृतमतः स्वकाकृतस्य मधुमतः उपहूतस्योपहूतो भक्षयामि मन्त्राभिभूतिर्यज्ञानां वाक् असावेहि अर्घोजागृविप्राण असावेहि अतिरः आक्रन्दवितरवान असावेहि अहस्तोस्मादिभ्युः असावेहि आदाशोपणः असावेहि कवे विप्रचित्ते श्रोत्र असावेहि सहस्रस्वभासाः पुरुषो नामास्य वृतो मध्येषु तन्वाहन्तथावेद असावेहि अग्निर्मे वाचिस्मृतः आकृतये कृतयन्मये अहममृते अमृतं ब्रह्मणि आयुर्वेदे प्राणे कृतः प्राणो हृदये हृदयन्मये अहममृते अमृतं ब्रह्मणि सूर्यो मेदश्रुतः हृदये हृदयन्मये अहममृते अमृतं ब्रह्मणि चन्द्रमा मे वरदश्रुतः मनो हृदये हृदयन्मये अहममृते अमृतं ब्रह्मणि विशो मे श्रोत्रे श्रुताः श्रोत्रको हृदये हृदयन्मये अहममृते अमृतं ब्रह्मणि आपो मे रेतश्रुताः रेतो हृदये हृदयन्मये अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रुता शरीरकं हृदये हृदयन्मये अहममृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसु श्रुताः लोमानि हृदये हृदयन्मये अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रुतः वनकं हृदये हृदयन्मये अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रुतः मूर्धा हृदये हृदयन्मये अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रुतः मन्युर्हृदये हृदयन्मये अहममृते अमृतं ब्रह्मणि आत्माव आत्मनुश्रुतः आत्मा हृदये हृदयन्मये अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनराजरागात् पुनः प्राणः पुनरागो तमागात् ऐश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः
प्रजापतिर्देवानसृजत ते पाप्मना सन्धिता अजायन्त तान् यद्यतु तस्माद्विद्यतु तमवृष्टतु यदवृष्टतु तस्माद्वृष्टिः तस्माद्यत्रैते देवते अभिप्राप्नुतः च हैवास्य तत्र पाप्मानं यतः पृष्ठतश्च सैषामीमागुंसाग्निहोत्र एव सम्पन्ना अथो आहुः सर्वेषु यज्ञक्रतुष्विति होष्यन्नव उपस्पृशेत् विद्युदसि विद्यमे पाप्मानमिति अथ हुत्वोपस्पृशेत् पृष्टिरसि पृष्ठमे पाप्मानमिति यक्ष्यमानो वेष्ट्वा वा विच हैवास्येते देवते पाप्मानं यतः पृष्ठतश्च अद्यगुंहो हारुणिः ब्रह्मचारिणेः प्रश्नान् प्रोच्य प्रतिघाय परेः प्रक्षन्दय्यां पातिं पृच्छ वेत्थ सावित्रा न वेत्था इति तमागत्य पप्रच्छ आचार्यो मा प्राहिषीत् वेत्थ सावित्रा न वेत्था इति सहोवाच वेदेति स कस्मिन् प्रतिष्ठित इति परोरजसीति कस्तद्यत् परोरजा इति एष वावस परोरजा इति होवाच य एष तपति एषोर्वाग्रजा इति स कस्मिन् देश इति सत्य इति किं तत् सत्यमिति तप इति कस्मिन्नु तप इति बल इति किं तद्बलमिति प्राण इति मास्म प्राणमति पृच्छ इति वाचार्यो अब्रवीदिति होवाच ब्रह्मचारी स होवाच प्लक्षोदय्यां वादिः यद्वै ब्रह्मचारिन् प्राणमत्य प्रक्ष्यः मूर्धा ते व्यपदिश्यतु अहमुद आचार्याच्छ्रेयान् भविष्यामि यो मा सावित्रे समवादिष्टेति तस्मात् सावित्रेण संवदेत स यो हवै सावित्रं विदुषा सावित्रे संवदते सः अस्मिन् श्रियं ददाति अनुहवा अस्मा असौ तपं श्रियं मन्यते अन्वस्मै श्रीस्तपो मन्यते अन्वस्मै तपोबलं मन्यते अन्वस्मै बलं प्राणं मन्यते स यदाह संज्ञानं विज्ञानं दर्शा दृष्टेति एष एव ततो अथ यदाह प्रस्तुतं विष्टतगुं सदा सन्पतीति एष एव ततो एष ह्येवतान्यहानि एष रात्रयः अथ यदाह चित्रः केतुर्दाता प्रदाता सविता प्रसविताभिशास्तानुमन्तेति एष एव ततो एष ह्येवतेऽह्नो मुहूर्ताः एष रात्रे एः अथ यदाह पवित्रं पवयिष्यन् सहस्रान् सहीयानरुणो रुणरजा इति एष एव ततो एष ह्येवतेऽर्धमासाः एष मासाः अथ यदाह अग्निष्टोम उक्थ्यो ओग्यरुतः प्रजापतिः संवत्सर इति एष एव ततो एष ह्येवते यज्ञक्रतवः एष अर्तवः एष संवत्सरः अथ यदाह इदानीं तदानीमिति एष एव ततो एष ह्येवते मुहूर्तानां मुहूर्ताः जनको हवै देहः अहोरात्रैः समाजगाम तगुंहोचुः यो वा अस्मान् वेद विजहत्पाप्मानमेति सर्वमाजरेति अभिस्वर्गं लोकं जयति नास्यामुष्मिन् लोके न क्षीयत इति विजहद्धवै पाप्मानमेति सर्वमाजरेति अभिस्वर्गं लोकं जयति नास्यामुष्मिन् लोके न क्षीयते य एवं वेद अहीनाः श्वथ्यः सावित्रं विदाञ्चकार सः हपुंसो हिरण्मयो भूत्वा स्वर्गं लोकमियाय आदित्यस्य सायुज्यं हपुंसो हवै हिरण्मयो भूत्वा स्वर्गं लोकमेति आदित्यस्य सायुज्यं य एवं वेद देवभागो हश्रौतरुषः सावित्रं विदाञ्चकार तगुं हवागदृश्यमानाभ्युवाच सर्वं बत गौतमो वेद यः सावित्रं वेदेति सहोवाच ऐषा वागसीति अयमहगुं सावित्रः देवानामुत्तमो लोकः गुह्यं महो बिभ्रदिति एतावति ह गौतमः यज्ञोपवीतं कृत्वा धो निपपात नमो नमः इति सहोवाच मा भैषीर्गौतम जितो वैते लोक इति तस्माद्येके च सावित्रं विदुः सर्वे ते जितलोकाः स यो ह वै सावित्रस्याष्टाक्षरं पदग्गु श्रियाभिषिक्तं वेद श्रिया हैवाभिषिच्यते घृनिर्दित्ते अक्षरे सूर्य इति त्रीणि आदित्य इति त्रीणि एतद्वै सावित्रस्याष्टाक्षरं पदग्गु श्रियाभिषिक्तं य एवं वेद श्रिया हैवाभिषिच्यते तदेतदृचाभ्युक्तम् अर्चो अक्षरे परमेभ्यो वन् यस्मिन् देवा अधिविश्वे निषेदुः यस्तन्न वेद किमृचा करिष्यति य इत्तद्विदुस्त इमे समासत इति न हवा एतस्यच्चा न यजुषा न साम्नार्थो अस्ति यः सावित्रं वेद तदेतत्परयद्देव चक्रम् आर्द्रं बिन्वमानस्तु स्वर्गे लोक एति विजहद्विश्वा भूतानि सम्पश्यतु आर्द्रो हवै बिन्वमानः स्वर्गे लोक एति
निजहं विश्वाभूतानि सम्पश्यन्नो य एवं वेद शोषो हवैवार्ष्णेजः आदित्येन समाजगाम तगुंहोवाच एहि सावित्रं विद्धि अयं वै स्वर्ग्यो ओग्निः पारयुष्णुरमृतात् सम्भूत इति एष वावस सावित्रः य एष तपति एहि मां विद्धि इति हैवैनं तदुवाच प्रजापतिर्देवान् संज्ञानं प्रस्तुतन्तान्यः अन्येष रात्रयश्चित्रः चित्रकेतुस्तेन्हो मुहूर्ता रात्रे पवित्रन्ते अर्धमासा अग्निष्टोमो यज्ञक्रतव इदानीं मुहूर्तानाञ्जनको हीना देवभागः कैशावाङ्माशूषो हवै षोडश इयं वावसरगः तस्या अग्निरेवसारघं मधु या एताः पूर्वपक्षापरपक्षयो रात्रयः तामधुकृतः यान्यहानि ते मधुवृषाः स यो हवा एतामधुकृतश्च मधुवृषागुश्च वेद कुर्वन्त्यः सीता अग्नौ मधु नास्ये पूर्तं धयन्ति अथ यो न वेद नः सीता अग्नौ मधु कुर्वन्ति धयन्त्यस्येष्टा पूर्तं यो हवा अहोरात्राणान्नामधेयानि वेद नाहोरात्रेष्वार्तिमार्च्छति संज्ञानं विज्ञानं दर्शा दृष्टेति एतावनुभाको पूर्वपक्षस्याहोरात्राणान्नामधेयानि प्रस्तुतं विष्णुतगुं सुतः संवतीति एतावनुभाकापरपक्षस्याहोरात्राणान्नामधेयानि नाहोरात्रेष्वार्तिमार्च्छति य एवं वेद यो हवै मुहूर्तानान्नामधेयानि वेद न मुहूर्तेष्वार्तिमार्च्छति चित्रः केतुर्धाता प्रधाता सविता प्रसविताभिषास्तानमन्तेति एतेन भाका मुहूर्तानान्नामधेयानि न मुहूर्तेष्वार्तिमार्च्छति य एवं वेद यो हवा अर्धमासानाञ्च मासानाञ्च नामधेयानि वेद नार्धमासेषु न मासेष्वार्तिमार्च्छति पवित्रं पवयिष्यन् सहस्रान् सहीयानरुणो रुणरजा इति एतेन भाका अर्धमासानाञ्च एतेन भागा अर्धमासानाञ्च मासानाञ्च नामधेयानि नार्धमासेषु न मासेष्वार्तिमार्च्छति य एवं वेद यो हवै यज्ञक्रतूनाञ्च तूनाञ्च संवत्सरस्य च नामधेयानि वेद न यज्ञक्रतुषु न संवत्सरः संवत्सरार्तिमार्च्छति अग्निष्टोम उक्त्यो ऋतुः प्रजापतिः संवत्सर इति एतेन भागा यज्ञक्रतूनाञ्च तूनाञ्च संवत्सरस्य च नामधेयानि न यज्ञक्रतुषु न संवत्सर आर्तिमार्च्छति एवं वेद यो हवै मुहूर्तानां मुहूर्तान् वेद न मुहूर्तानां मुहूर्तेष्वार्तिमार्च्छति इदानीं तदानीमिति एते वै मुहूर्तानां मुहूर्ताः न मुहूर्तानां मुहूर्तेष्वार्तिमार्च्छति य एवं वेद अथो यथा क्षेत्रज्ञो भूत्वा न प्रविश्यान्नमत्ति एवमेवैतान् क्षेत्रज्ञो भूत्वा न प्रविश्यान्नमत्ति स एतेषामेव स लोकतागुं सायुज्यमश्नुते अपवनमृत्युञ्जयति य एवं वेद कश्चिद्धवा अस्मान् लोकात् प्रेत्य आत्मानं वेद अयमहमस्मीति कश्चित् स्वलोकं न प्रतिप्रजानाति अग्निमुग्धो हैव धूमता आन्तः स्वलोकं न प्रतिप्रजानाति अथ यो हैवैतमग्निगुं सावित्रं वेद स एवास्मान् लोकात् प्रेत्य आत्मानं वेद अयमहमस्मीति स स्वलोकं प्रतिप्रजानाति एष उभेवैनं तत्सावित्रः स्वर्गं लोकमभिवहति अहोरात्रैर्वा इदगुं सयुग्भिः क्रियते इति रात्राय दीक्षिषत इति रात्राय व्रतमुपागुरिति तानिहानेवं विदुषः अमुष्मिन् लोकेशे वधिन्धयन्ति धीतगुं हैवसशे वधिमनुपरेति अथ यो हैवैतमग्निगुं सावित्रं वेद तस्य हैवाहोरात्राणि अमुष्मिन् लोकेशे वधिन्नधयन्ति अधीतगुं हैवसशे वधिमनुपरेति भरद्वाजो त्रिभिरायुर्भिर्ब्रह्मचर्यमुवाच तगुं हजीर्निगुस्थविरगुं शयानम् इन्द्र उपव्रज्योवाच भरद्वाज यज्ञे चतुर्थमायुर्दद्या किमेनेन कुर्या इति ब्रह्मचर्यमेवैनेन चरेयमिति होवाच तगुं हत्रीं गिरिरूपानभिज्ञातानि पदर्शयाञ्चकार तेषागुं हैकैकस्मान् मुष्टिना ददे स होवाच भरद्वाजेत्यामन्त्र्या वेदा वा एते अनन्ता वै वेदा आह एतद्वा एतैस्त्रिभिरायुर्भिरन्ववोचथाः अथ त इतरदननूक्तमेव ये हीमं विद्धि अयं वै सर्वविद्येति तस्मै हैतमग्निगुं सावित्रमुवाच तगुं सविदित्वा अमृतो भूत्वा स्वर्गं लोकमियाय आदित्यस्य सायुज्यम् अमृतो हैव भूत्वा स्वर्गं लोकमेति आदित्यस्य सायुज्यं य एवं वेद एषो एव त्रयी विद्या यावन्तगुं हवै त्रय्या विद्यया लोकं जयति तावन्तं लोकं जयति य एवं वेद अग्नेर्वा एतानि नामधेयानि अग्नेरेव सायुज्यगुं स लोकतामाप्नोति य एवं वेद वायोर्वा एतानि नामधेयानि वायो
देव सायुज्यकं स लोकतामाप्नोति य एवं वेद इन्द्रस्य वा एतानि नामधेयानि इन्द्रस्यैव सायुज्यकं स लोकतामाप्नोति य एवं वेद बृहस्पतेर्वा एतानि नामधेयानि बृहस्पतेरेव सायुज्यकं स लोकतामाप्नोति य एवं वेद प्रजापतेर्वा एतानि नामधेयानि प्रजापतेरेव सायुज्यकं स लोकतामाप्नोति य एवं वेद ब्रह्मणो वा एतानि नामधेयानि ब्रह्मण एव सायुज्यकं स लोकतामाप्नोति य एवं वेद स वा एषो अग्निरपक्षपुच्छो वायुरेव तस्याग्निर्मुखम् असावादित्यश्रः स यथेते देवते अन्तरेण तत्सर्वगो सीव्यति तस्मात् सावित्रः ज्ञानको सावित्रः हरिः ओम् సర్వం శ్రీ పరబ్రహ్మార్పణమస్తు, దత్తాత్రేయ స్వామి అర్పణమస్తు, అనసూయమాత అనుగ్రహ ప్రాప్తిస్తు. ఈరోజు చాలా సుదినం. ఈ జీవుడి సంకల్పాన్ని అనసూయమాత అనుగ్రహించి మరి ఈ సాయి గారి చేత ఈ సావిత్రి పన్నాన్ని పూర్తిగా మరి పఠించి అందరికీ అందిస్తున్నారు. ఇది అందరూ కూడా వినాలి. విన్న తర్వాత సకల శుభాలు కూడా పొందాలని కోరుకుంటూ అందరికీ కూడా దత్తాత్రేయ స్వామి వారి యొక్క దివ్యానుగ్రహం సంపూర్ణంగా లభించాలని ఆశిస్తూ జై గురుదత్త, శ్రీ గురుదత్త. శ్రీపాదరాజం శరణం ప్రపద్యే, శ్రీదత్తరాజం శరణం ప్రపద్యే. థ్యాంక్ యూ.